विश्वाक्षं विश्वशम्भवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविगं समुद्रेऽन्तं विश्वशम्भवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यान्ते नाभ्यामुपरितिष्ठते ज्वालमालाकुलं बाधे विश्वस्यायतनं महत् सन्ततकं चिराविस्तुलं भत्याकोशसन्निभम् तस्याहते सुचिर्गं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चित् विश्वतोऽग्निवदन्तिष्ठन्नाहारमदरः कविः तिर्यगोदमदर्श्यायि रश्मस्तस्सन्तता सन्ता तस्य मध्ये वह्निशिखा अनियोर्ध्वा व्यवस्थितः नीरतो यत मध्यस्था विद्युन्नेकेव भास्वरा तस्यामृतकं सतिमहि तन्नो विष्णु प्रचोदयात् हर नमः पार्वतीपते।